सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मोहजालं। कश्चन महात्मा ब्रह्मण्ये कदाचित् मनोहरपुरम् अगच्छत्। तत्र माधवः नाम वणिकः तेन दृष्टः। माधवः श्रमशीलः, निर्वञ्चनपरोपकारी च। तस्मिन् दयां प्राप्य महात्मा तम् अवदत्, अहं मम सामर्थ्येन भवन्तं स्वर्गं प्रापयितुम् इच्छामि, आगम्यतां मया सह इति। तदा माधवः, अहं पुत्ररहितः, पुत्रः एव नरकात् त्रायते, अतः पुत्रप्राप्तेः अनन्तरम् अहम् आगमिष्यामि भवता सह इति। पुत्रप्राप्तिरस्तु इति आशीर्वादं कृतवान् महात्मा। कालान्तरे माधवेन पुत्रौ प्राप्तौ। केषाञ्चित् वर्षाणाम् अनन्तरं महात्मा पुनरपि माधवसमीपं गत्वा अवदत्, इदानीं स्वर्गं गच्छाव इति। मम पुत्रौ अल्पवयस्कौ स्तः, तयोः परिपालनं कः कुर्यात् मत्तः ऋते, अतः अग्रे कदाचित् आगमिष्यामि इति अवदत् माधवः। बहूनि वर्षाणि अतीतानि। तदनन्तरं महात्मा पुनरपि माधवस्य गृहम् आगतवान्। माधवः तेन गृहे न दृष्टः। योगबलेन महात्मा ज्ञातवान् यत् माधवः वार्धक्यं प्राप्य मरणस्य अनन्तरं वृषभजन्म प्राप्तवान् अस्ति इति। सः वृषभसमीपं गत्वा अवदत्, किम् इदानीं मया सह भवान् स्वर्गम् आगच्छेत् इति। मम पुत्रौ इतोपि न स्वावलम्बिनौ, अतः अहं कृषिकार्ये शकटवहने च तयोः सहाय्यं कुर्वन्नस्मि। मम सहाय्यं विना तौ निर्धनौ भवेताम्, अतः इदानीम् अहं न आगमिष्यामि इति। ततः प्रतिगतः महात्मा केषाञ्चित् वर्षाणाम् अनन्तरं तत्र आगतवान्। तदा माधवेन कुक्कुरजन्म प्राप्य गृहरक्षणं क्रियमाणम् आसीत्। स्वर्गं प्रति गमनं यदा महात्मना स्मरितं तदा कुक्कुरः अवदत्, मम स्नुषा गृहे एकाकिनी तिष्ठति। यदि अहं गृहरक्षणं न कुर्यां तर्हि चोराः सर्वं चोरयेयुः। तस्मात् अग्रे कदाचित् भवता सह आगमिष्यामि इति। पुनः महात्मा यदा आगतः तदा माधवः मण्डूकजन्म प्राप्तवान् आसीत्। महात्मना स्वर्गगमनविषयः यदा उपस्थापितः तदा मण्डूकः अवदत्, अहम् अत्र पङ्के वसन् अपि पौत्रमुखदर्शनं प्राप्नोमि। प्रतिदिनं ते यदा विद्यालयं गच्छन्तः भवन्ति तदा। एतद् भाग्यं किं स्वर्गे प्राप्येत् न खलु? अतः अहं स्वर्गं प्रति आगन्तुं न इच्छामि इति। अहो मोहजालस्य प्राबल्यं। हस्तगतां स्वर्गप्राप्तिमपि एषः तिरस्कृतवान् बहुधा। नित्यं जन्म प्राप्य अपि विवेकस्तु न प्राप्तः एतेन इति स्वगतं वदन् ततः निर्गतवान् महात्मा।